ॐ श्री इष्टदेवाय नमः। ॐ श्री गोलुदेवाय नमः। ध्यानम्। वन्दे शक्तिधरं देवं वन्दे विशुद्धविग्रहं वन्दे वटुकावतारं गोलुदेवं कृपानिधिं। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते।
धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेत् यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम् नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेत् यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम् नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव
गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं
बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी
भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेत् यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेत् यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः।
भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते। धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते। अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः। इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाननाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः। नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम्। नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः
प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाणनाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः। स्तोत्रम् नमः सर्वहितार्थाय सर्वकामप्रदायिने न्यायप्रियाय देवाय न्यायाय ते नमः। कत्युरान्वयसम्भूतः प्रजापालनतत्परः शास्ताप्रेतपिशाचानां झालुपुत्रो प्रशस्यते धीवराभ्यां पालिताय कालिकागर्भजाय च दिव्यरूपस्वरूपाय बालरूपाय ते नमः। गौराङ्गः गौरवदनः श्वेताम्बरधरो वशी भैरवस्यावतारोऽयं गोलुदेवो विशिष्यते अश्वारूढो धनुर्धारी धूमाकोटपुराधिपः दुग्धप्रियः कृपामूर्तिः ओषणीशो दानतत्परः इष्टदेवस्वरूपाय सर्वसिद्धिप्रदाय च शैमाणनाशकायैव गोलुदेवाय ते नमः। चम्पावतगणाधीशः चितै भूमिराजितः पञ्चदेवभागिनेयो नमस्योऽस्ति दयानिधिः नमो राजाधिराजाय शक्तिपुञ्जाय वे नमः। भक्तवत्सलदेवाय न्यायाधीशाय ते नमः। गोलवष्टकमिदं पुण्यं पठेति यः गोलुसन्निधौ सर्वकामान् वाप्नोति श्रेयः प्राप्नोति च सर्वदा। सर्वरक्षाकरं नित्यं सर्वपापप्रणाशनं त्रिसन्ध्यं यो स्मरेद् नित्यं बाधामुक्तो भवेन्नरः।